ओम श्री कृष्ण परब्रह्मणे नमः। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। राजविद्या राजगुह्ययोगः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात्। आंटी राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावहमं धर्म्यं सुसूहं कर्तुमव्ययम्। भवि ओके मैं अश्रद्धा दाना पुरुष धर्मस्याच्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि। मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं ते स्ववस्थितः। न च मत्स्थानि निपूतानि पश्यमेव योगमैश्वरम् भूतपृच्छन्न च भूतस्थः ममात्मा भूतभावनः। यथाकाशस्थितो नित्यं वायु सर्वत्र गोमहान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम्। प्रकृतिं स्वमवष्टभ्य विसृजामि पुनः पुनः भूत भूतग्राममिमं कृष्णम् अवशं प्रकृतेर्वसात्। न च मां तानि कर्माणि निबध्नन्ति धनञ्जयम् उदासीनवदासीनम् अशक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मामूता मानुषीं तनुमाश्रितं परं भावं जानन्तः मम पूतमहेश्वरम्। मोघाशमोघकर्माणः मोहज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां यदन्तच्च दृष्टवृत्ताः नमस्यन्तच्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते ये एकत्वेन पृथक्त्वेन बहुता विश्वतो मुखम्। अगं क्रतुरकं यज्ञक स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यम् अहमग्निरकं हुतम्। पिताहमस्य जगतः माता ताता पितामहः वेद्यं पौत्रमोङ्कारः रुक्षाम यजुरेव च। कतिर्भर्ता प्रभो साक्षी निवास शरणं सुहृत् प्रभव प्रलय स्थानं निधानं बीजमव्ययम्। तपाम्यहमहं वर्षं निगृह्णाम्युत्सृजामि च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन। त्रैविद्या मां सोमपा पूतपापा व्यज्ञरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् असनन्ति दिव्यान् भोगान्। तेन तं भुक्त्वा स्वर्गलोकं ते कोल सौण्ड मै दुसरं टोन् भवति तं कोल भुक्त्वा कोल दीयया हाय हाय भव्य ओके ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विसन्ति एवं त्रयी धर्ममनुप्रपन्न कदा कदं काम काम लभन्ते। अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। येऽप्यन्यत्
देवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वज्ञानां भोक्ता च प्रभुरेव च न तु मामपि जानन्ति तत्त्वेनातश्च्यवन्ति ते। यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रताः भूतानि यान्ति भूतेज्या यान्ति मत्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युः ब्रह्म पहृदम् अस्नामि तात्मनः यत्करोषि यदश्नासि यज्जुहोषि तदासि यत् पश्यसि कौन्तेय तत्कुरुष्व मदर्पणम्। शुभाशुभफलैरेवं मोक्ष्यसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैस्यसि समोहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि ते तेषु साप्यहम् अपि चेत् सुदुराचारः भजते मामनन्यभाक् साधुरेव समन्तव्यहं सम्यग्व्यवसितो हि सः। क्षिप्रं भवति धर्मात्मा सस्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तप्रणश्यति मां हि पार्थ यपाश्रित्य येऽपिच्छि पाम येऽपिच्छिपापयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति परां गतिम् भवि म्यूटुं सङ्गरास् भवि ओ किं पुनर्ब्रह्मणा पुण्याः भक्ता राजर्षयस्तताम् अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम्। मन्मना भव मद्भक्तः मत्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुज्ञयोगो नाम नवमोऽध्यायः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष जनार्दन कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि सर्वं श्रीकृष्णार्पणमस्तु सर्वजनो सुखिनो भवन्तु ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदक्ष्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ Thank you, Auntie. Thank you, Bhavi. Thank you, Thank you.